नमस्ते भगिनी। नमस्ते भगिनी। अथ श्रीमन्नारायणीयम् एकत्रिंशत्तमं दशकम् बलिदर्पहरणवर्णनम्। प्रीत्या दैत्यस्तव तनुमहः प्रेक्षणात् सर्वथापि त्वामाराध्यन् नयितरचयन् नञ्जलिं सञ्जगाद। मत्थः किन्ते समभिलषितं विप्रसूनो वदत्वं वित्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्य दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासितत्वं सर्व सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मां त्रिपदमीकीं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किमन्मुनेत् याल् सर्वां भूमिं वृणु किममुनेत् यालपत्वां सदृप्यन् यस्मादर्पात्रिपदपरिपूर्ति यक्षः क्षेपवादान् बन्धं चासावगमददर् गाढोपशान्त्यै पादत्रय्या यदि न मुदि पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामेत्थतोऽयम् दैत्याचार्यस्तव खलु परीक्षिथिनः प्रेरणार्थम् मामादेयं हरिरयमिति व्यक्तमेवाबभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्य दास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयत्तोयपूर्वं निस्सन्देहन्दिति कुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुरिषयस् सामराः पुष्पवर्षम् दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजा उच्चैरुच्चैरवृधदवधीकृत्य विश्वाण्डभाण्डम् तत्त्वापाद तत्त्वत्पादाग्रन्निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितो यैरसि चदपुनाद्य ज्वल जलौ विश्वलोकान् हर्षोत्कर्षात् सुबहुननुते खेचरैरुत्सवेऽस्मिन् भेरी निघ्नन् भुवनमचर जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्ध युद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात् कालात् मायं वसति पुरतो यद्वशात् प्राजिता स्मः किं वा युद्धैरिति बलिगिरातीथ पातालमापुः पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः
तार्तीयीकन्दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्य वीत्वा दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्ते स्तोत्रिदिव विजयी वासवत्सं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिन्तं विप्रैः सन्तानितमखवरः पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम 31तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते धन्यवादः भगिनी Very nice. Third shloka, third pada. यस्मादर्पा त्रिपदपरिपूर्त्याक्षमः क्षेपवादान् बन्धं चास् Okay. Paripudya Kshamaha Kshepavadan. Right? क्षमः Yeah. Yes. First time it was not heard properly. Oh. Okay. Seventh shloka, third pada. Seventh thought. हर्षोत्कर्षात् सुबहुननुते खेचरैरुत्सवेऽस्मिन् Nandrite. Kecharai Nandrite. ननृते. Yeah. One ru is there. ननृते. Yeah. हर्षोत्कर्षात् सुबहुननृते. Yes. ननृते. Yeah. Okay. And ninth shloka, fourth pada. प्रह्लादस्तं स्वयमुपगतो मानयन्नस्त्यवीत्वाम् मानयन्नस्तवीत्वम्. Yes. नस्तवीत्वा. धन्यवाद भगिनी. धन्यवादः. I am logging out, भगिनी. Thank you. Okay. नमस्ते भगिनी. नमस्ते भगिनी. अथ श्रीमन्नारायणीयम् 31तमं दशकं बलिदर्पहरणवर्णनम् प्रीत्या दैत्यस्तव तनुमः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नचितरचयन्नञ्जलिं सञ्जगाद मत्तः किं ते समभिलषितौ विप्रसूनो वदत्वं वित्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिकिरमुपाकर्ण्यकारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासि तत्त्वं सर्वं देहीति निकथिते तस्य हास्यन्न वा स्यात् विश्वेशं मान्त्रिपदमिह की याचसे बालिशस्त्वं सर्वां भूमिवृण किममुनेत्यालपत्वां स दृप्यन् यस्मात्तर्पात्रिपथपरिपूर्त्यक्षमः क्षेपवादान् बन्धुं चासावगमततदर्होऽपि काढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते तातु कामेत्तोऽयं दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणातं मामे देयं हरिरयमिति व्यक्तमेवापभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम् एव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजतयितया दत्तपात्याय तुभ्यं चित्रं सकलमपि स प्रार्पयत्तोयपूर्वम्
निस्सन्देहञ्चिति कुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाणे मुमुचुऋषयः सामराः पुष्पवर्षम् दिव्यं रूपं तव च ददितं पश्यता विश्वभाजा उच्चैरुच्चैरवरुद्धवधीकृत्य विश्वाण्ड भाण्डम् तत्पादाग्रन्निजपदकथं पुण्डरीकोद्भवोऽसौ कुण्डितो यैरसि च पुनात् यज्जलौ विश्वलोकान् हर्षोत्कर्षात् सुपकुननुते हेचरैरुत्सवेऽस्मिन् भेरिन्निघ्नन् मचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्तुवनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्कताभङ्गमापन् कालात्मावौ वसति पुरतो यत्पश्चात् प्राक्चिदा स्मः किवो युद्धैरिति पलिगिरा तीर्थपाताल मापुः पाशैर्बर्धं पतकपतिना दैत्यमुच्चैरवादीः तार्ती ईकन्दिश मम पतं किन्न विश्वेश्वरोऽसि पादं मुद्धि प्रणय भगवन् नित्यकम्बो वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन् नस्तवीत्वा दर्पोचित्यै विकितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिवविजयी वासवत्वं च पश्चात् मत्सा ऊज्यं भज च पुनरित्यन्वगृह्णा बलिं विप्रैः सन्तानितमघवरः पाहि वाताल एष इति श्रीमन्नारायणीये बलितर्पहरणवर्णनं नाम 31तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Yes, Bhagini, very well recited. Fourth shloka, fourth pada. मामातेयं हरिरयमिति व्यक्तमेवावभाषे Oh, it's correct. Seventh shloka, third pada. हर्षोत्कर्षा सुपकुनिनुर्ते खेचरैरुत्सवेऽस्मिन् It's not nindrite, it's nandrite. ननुरुते Nandrite khechare. That K Yes. is Mahaprana, not the cha. Okay? Oh. You are stressing in cha. चा ओके You have to stress the ka. ओके कर्षोत्कर्षात् सुपकुननुरुते खेचरैरुत्सवेऽस्मिन् It is not karsho, it is harsho. Ha. ओके Okay? हर्षोत् Yeah. ओके And the ninth shloka, first pada. पाशैर्बर्धं पतकपतिना दैत्यमुच्चैरवादीः Pashair baddam. It's not bardam. Pashair baddam only. पत्तमले ओके मगनी somebody said पत्तम ओके It's पत्तम not baddam. ओके This ra is in the front of the pa. Pashair baddam. ओके It's not pashair baddam. Okay? ओके And 10th shloka, third pada. मत्सा उज्यं भजच पुनरित्व्यन् गृह्णा बलिन्तम् It's not matsa ujyam. Matsa yujyam. It's you. It is not who. ओके Who is मत्सा different from you, right? मत्सा युज्यं Matsa yujyam. भजच Punarit yanva grinhavadan balintam. पुनरित्यन्व गृह्णा बलिन्तम् Balintam. Yes. Okay, Bhagini. Dhanyavada. धन्यवादः भगिनी नमस्ते भगिनी Namaste, Bhagini. अथ श्रीमन्नारायणीयम् 31तमं दशकं बलिदर्पहरणवर्णनम्
प्रीत्या दैत्यस्तव तनुमहः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नचितरचयन्नञ्जलिं सञ्जगाद मत्तः किन्ते समभिलिषितौ विप्रसूनो वदत्वं वित्तं भक्तं भवनमवनीवापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथ त्वं सर्वं देहीति तु निगदिते कस्य हास्यन्न न वा स्यात् विश्वेशं मां त्रिपदमिह कियच्च से बालिशस्त्वं सर्वां भूमिं वृणु किममुनेत्यालपत्वान् सदृप्यन् यस्माद्दर्पात् त्रिपदपरिपूर्य क्षमः क्षेमवादान् बन्धन् चासावगमदतदर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामेऽथ तोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणात्तं तं मामादेयं हरिहरयमिति व्यक्तमेवाबभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहम् दास्याम्येव स्थिरमिति वदन् काश्यशप्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यम् चित्रं चित्रं सकलमपि स प्रार्पयत्तो यपूर्वम् निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुर्षयः सामराः पुष्पवर्षं दिव्यं रूपं तव च तदिदं पश्यता विश्वभाजाम् उच्चैरुच्चैरवृधतवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रन्निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितो यैरसिचदपुनाद्यज्जलौ विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते खेचरैरुत्सुवेऽस्मिन् भेरीन्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्तनुमतिमृते भर्तृरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता हङ्गमापन् कालात्मा यौ वसति पुरतो यद्वशात् प्राग्जिता स्मः इवो यद्धैरिति बलिगिरा तेऽथ पाताళमापुः पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः तार्तीकं दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्पौ वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीत्वाम् दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु तृतीवविजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तं विप्रैः सन्तानितमखवरः पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम
एकत्रिंशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते. Nice, Bhagini. Thank you. First shloka, third pada. Third pada. Mattah kinte samabhalishitam viprarusuno vadatvam. It is not samabhalishitau, it is samabhilashitau. Samabhi. Oh, yeah. Oh, Mattah samabhilashitau. kinte samabhilashitau Yes. viprasuno vadatvam. Yes. And third shloka, first pada. विश्वेशं मां त्रिपदमिह कियाचसे बालिशस्त्वम्. Now it's correct. And fourth shloka, fourth pada. मामादेयं हरिहरयमिति व्यक्तमेवाबभाषे. Repeat once more. मामादेयं हरिरयमिति व्यक्तमेवाबभाषे. Yeah. You added one alphabet. Yeah. Okay. Fifth shloka, second pada. दास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः. Okay. First time you said sthiramati vadan. Oh, okay. स्थिरमिति. Okay. Seventh shloka, third pada. हर्षोत्कर्षात् सुबहुननृते खेचरैरुत्सवेऽस्मिन्. Eighth shloka, fourth pada. किवो युद्धैरिति बलिगिरा तेथ पाताళमापुः. Once more. किवो युद्धैरिति बलिगिरा तेथ पाताళमापुः. Yes. Correct. Dhanyavada. Thank you, Bhagini. धन्यवाद. Thank you. नमस्ते भगिनी. Namaste, Bhagini. अथ श्रीमन्नारायणीयम् 31तमं दशकं बलिदर्पहरणवर्णनम्. प्रीत्या दैत्यस्तव तनुमहः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नचितरचयन्नञ्जलिं सञ्जगाद. मत्तः किन्ते समभिलषितौ विप्रसूनो वदत्वं वित्तं भक्तं भवनमवनीर्वापि सर्वं प्रदास्ये. तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन्. भूमिं पादत्रयपरिमितां प्रार्थयामासिथ त्वं सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात्. विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनेत्यालपत्वां सदृप्यन्. यस्माद्दर्पात् त्रिपदपरिपूर्त्य क्षमः क्षेपवादान् बन्धं चासावगमदतदर्होऽपि गाढोपशान्त्यै. पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामेऽर्थतोऽयम्. दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणात्तम् मामादेयं हरिरयमिति व्यक्तमेवाबभाषे. याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽपि
प्रयुक्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि सप्रार्पयत्तोयपूर्वम् निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुरुषयः सामराः पुष्पवर्षम् दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृद्धदवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डीतोयैरसि च पुनाद्यज्जलौ विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते खेचरैरुत्सवेऽस्मिन् भेरीन्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायौ वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तीर्थपातालमापुः पाशैर्बद्धं पदकपतिना दैत्यमुच्चैरवादीः तार्तीयीकन्दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पौ वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीत्वाम् दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिन्तं विप्रैः सन्तानितमखवरः पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम 31तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Bhagini. No mistakes. Thank you. Thank you. Namaste, Bhagini. Yes. अथ श्रीमन्नारायणीयम् 31तमं दशकं बलिदर्पहरणवर्णनम् प्रीत्या दैत्यस्तव तनुमहः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नजितरचयन्नञ्जलिं सञ्जगाद मत्तः किन्ते समभिलषितौ विप्रसूनो वदत्वं वित्तं भक्तं भवनमवनीवापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्
तापत्रयपरिमितां प्रार्थयामासिद्धत्वम् सर्वं देहि तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मां त्रिपदमिह कियाचसे बालिशस्त्वं सर्वां भूमिर्वृणुकिममुनेत्यालपत्वां सदृप्यन् यस्मादर्पा त्रिपदपरिपूर्त्यक्षमः क्षेपवादान् बन्धं चासात्वकमदतदर्भोऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैनापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामेऽथ तोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणातं मामादेयं हरिरयमिति व्यक्तमेवाबभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहम् दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाध्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयत्तोयपूर्वम् निस्सन्देहन्दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुऋषयः सामराः पुष्पवर्षम् दिव्यं रूपं तव च ददितं पश्यता विश्वभाजाम् उच्चैरुच्चैरवृधदवधीकृत्य विश्वाण्डभाण्डम् पत्पादाङ्ग्रन्निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डीतो यैरसि च दपुनात्यञ्जलौ विश्वलोकान् हर्षोत्कर्षात् सुबहुननुते केचरैरुत्सवेऽस्मिन् भेरिन्निघ्नन् भुवनमचर जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायौ वसति पुरतो यद्वशात् प्राग्जिता स्मः किवो युद्धैरिति बलिगिरा तीर्थपातालमापुः पाशैर्बद्धं पदकपतिना दैत्यमुच्चैरवादीः यार्तीकन् दिश मम पदं किन्न विश्वेशरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्पौ वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीत्वाम् दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु स्त्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णाबलिं तं विप्रैः सन्तानितमखवरः पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम 31तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Uttamam Bhagini, very nice. Only 7th shloka, first pada. पत्पादाङ्ग्रन् It is not angran, it is only agran. Yeah. You repeat it. पत्पादाग्रन् निजपदगतं पुण्डरीकोद्भवोऽसौ. Yes. Otherwise, excellent. धन्यवाद. Yeah, धन्यवाद.
नमस्ते भगिनी। नमस्ते भगिनी। अथ श्रीमन्नारायणीयम् 31तमं दशकं बलिदर्भहरणवर्णनम्। प्रीत्या दैत्यस्तव तनुमहः प्रेक्षणात् सर्वथापि त्वामाराध्यन्न जितरचयन्नञ्जलिं सञ्जगात। मत्तः किन्ते समभिलषितौ विप्रसूनो वद त्वं वित्तं भक्तं भवनमवनीव वापि सर्वं प्रतास्ये। तामक्षीणां बलिगिरमुपकर्ण्यकारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथ त्वं सर्वं देहि दितुनिगदिते कस्य हास्यन्न वा स्यात्। विश्वेशं मान् त्रिपथमिह क्यु याचसे बालिशस्त्वं सर्वां भूमिं वृणुकिममुनेत् यालपत्वां सधृप्यन्। यस्माद्धर्पात्रिपथपरिपूर्त्य क्षमः शेपवादान् बन्धं चासावगमददर् कोऽपि गाढोपशान्त्यै। पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दादुकामेऽथ तोयम्। दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणार्थं मामादेयं हरिरयमिति व्यक्तमेवाभभाषे। याजत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः। विन्ध्यावल्या निजतयितया दत्तपद्पाध्याय तुभ्यं चित्रं चित्रं सकलमभिस प्रार्पयत्तोयपूर्वं। निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुर्षयः सामराः पुष्पवर्षम्। दिव्यं रूपं तव च ददितं पश्यता विश्वभाजाम् उच्चैरुच्चैरवृथदवधि कृत्य विश्वाण्डभाण्डम्। त्वत्पादाग्रन्निजपदघतं पुण्डरीकोद्भवोऽसौ कुण्डितो यैरसिजत पुनाध्यज्वलौ विश्वलोकान्। हर्षोत्कर्षात् सुबहुननुर्थे फेचरैरुत्सवेऽस्मिन् भेरीन्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली। तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेदैर्भवदनुचरैः सङ्गता भङ्गमापन्। कालात्मायौ वसति पुरतो यद्वशात् प्राग्जिता स्मः किवो युद्धैरिति बलिगिरा एथ पातालमापुः। पाशैर्बद्धं पतकपतिना दैत्यमुच्चैरवादीः तार्तीयीकन् दिश मम पतन् किन्न विश्वेश्वरोऽसि। पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पौ वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्यस्तवित्वाम्। दर्पोच्छित्यै विहितमखिलन् दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिधिव विजयी वासवत्वं च पश्चात्। मत्सायुज्यं भज च पुनरित् यन्वगृह्णा बलिं तं विप्रैसन्दानितमखवरः पाहि वातालयेश। इति श्रीमन्नारायणीये
बलिदर्पहरणवर्णनन्नाम 31तमं दशकं समाप्तं नारायणा अखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते Good, Bhagini. Very nice recitation. And ಧನ್ಯವಾದಗಳು first of all, in Balidarpa Haranavarnanam, nothing is Mahaprana. All are Oh. Alpaprana only. बलिदर्पहरणवर्णनम् Varnanam. Yeah, don't stress in the da. Okay? Okay. It is not Mahaprana. And can you recite third shloka, first pada, Bhagini? third Third First. shloka, first pada. विश्वेशं मां त्रिपदमिह क्यू याचसे भालिशस्त्वम् It is not Q, it is ki. So it is the next word is starting with ya, right? आमां So it is की yachaste. की Yes. done yes ಧನ್ಯವಾದಗಳು ಭಗಿನಿ Okay. And seventh shloka, second pada. seventh second कुण्ठितो यैरसिचथ पुनद्यज्वलौ विश्वलोकान् It is Kundito yai rasichada punadyajjalau. It is not yajwalau. It is yajjalau. Two jars तो are there. यैरसिचथ पुनद्यज्जलौ Yeah. यज्जलौ विश्वलोकान् Yes. It is not yajwalau. Okay. Okay, bhai. And you recite ninth shloka, full shloka. पाशैर्बन्धं पतकपतिना दैत्यमुच्चैरवाधीः तात्तीयीकन्दिश मम पतङ् किन्न विश्वेश्वरोऽसि पादं मूर्धिनि प्रणय भगवन्नित्यकम्बौ वदन्तं प्रह्लादस्तं स्वयमुभगतो मानयन्यस्तवित्वाम्. Yes. First shloka, it is not Pashaid Bandham. Baddam. It is Pashaid Baddham. The Pashaid second da is Baddham. Mahaprana. Yeah. Pashaid Baddham. Baddham. Okay. Baddham. And in the third one, it is not Padam Murdhani. It is Murdhani only. Id. Padam Murdhini. Yes. Half down is there. Okay. Okay. Padam Murdhani Pranaya Bhagavan Nitya Kampau Vadantam. And in the last pada, Prahladastam Swayamupagato Manayan Nastavitvam. These Dirgha. मानयन्नस्तवित्वाम् मानयन्नस्तवित्वाम्. Yes. ಧನ್ಯವಾದಗಳು. ಧನ್ಯವಾದ. ಲಾಗು